देवेभ्यो नमो नमः। विरूपेभ्यो विश्वरूपेभ्यो नमो नमः। ॐ गणनान्त्वा गणपतिं प्रियाणां च प्रियपतिगुङ्गवामहे पशुर्मम आहमजानि गर्भधमातमजासि गर्भधमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय च धीमहि तन्नो दन्ते प्रचोदयात्। सिद्धिबुद्धिसहिताय भगवान् श्रीमन्महागणाधिपते नमः। दिव्यमन्त्रपुष्पाञ्जलिः समर्पयामि नमः। श्रीमन्महागणाधिपते नमः। सम्पूजिता गणेश जी का ध्यान कर दो। श्रीमन महागणाधिपते नमः। ॐ ध्रुवाक्षपुष्पं कपिलो गजकर्ण लम्बोदरस्य विघ्नोपरिनागणाधिप धूम्रकेतो गणाध्यक्षो भालचन्द्रो ज्ञाननं द्वादशेतानि नामानि यो पठिर्यादपि विद्यारम्भे विवाहे च प्रवेशे निगमे तथा संग्रामे संकटे च विनतस्तन्न जायते। शुक्लाम्बरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नं वन्दनं ध्याये सर्वविघ्नोपशान्ति सिद्ध्यार्थं पूजितो यो सुरासुरे सर्वविधिरुचे तस्मै श्रीगणाधिपतये नमः। यत्र योगीश्वरो विष्णु यत्र पार्थो दुर्लभः तत्र श्रीवीर्योति ध्रुवाणि त्रिपदेवो त्रिपादे केशामित्यं युक्तानां योगक्षेमं ध्याम्यामि स्मृति सुखकल्याणं भाजनं यत् जायते पुरुषं समजं नित्यं प्रजामि शरणं हरि। सर्वेषां कार्येषु त्रिषु भुवनेश्वरां देवादिशुद्धनो सिद्धिं ब्रह्मा विष्णु मेषां सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयसु भगवान् मङ्गलायतनो हरि। लाभतेषां जयस्तेषां कृतेषां प्राय येषामिन्द्रियवरश्याम हृदयस्थो जनार्दन विनायकं गुरुर्भानो ब्रह्मा विष्णु मेषां सरस्वती प्रणम्यादौ सर्वकार्यासिद्धिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवलं तदेव लक्ष्मीपते श्रीस्वामी सर्वमाङ्गल्यमाङ्गल्ये श्री सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणे नमस्ते। भगवान् श्रीमन्महागणाधिपते नमो उपाध्योपाध्यं वस्तु अर्घ्यं धियामि समर्पयामि नमः। चन्दनं समर्पयामि नमो ईश्वर नमस्तुभ्यं नमो मूषकवाहनं गन्धं घ्राणदेवी सरस्वत्यं विवर्ध अक्षतान्तं समर्पयामि नमः। पुष्पं नैवेद्यं निवेदयामि नमः। हरि ओं फलं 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 समर्पयामि नमः। समर्पयामि ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननागसुतयज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्नाशन पराय गणेश्वराय सर्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय त्रिभावनाय भक्तं प्रसन्न वरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विश्वरूपाय ते नमः। नमस्ते रुद्ररूपाय गिरिरूपाय ते नमः। विश्वरूपं स्वरूपाय नमस्ते ब्रह्मचारिणे भक्तिप्रदेवाय नमस्तुभ्यं विनायकं भगवान् श्रीमन्महागणाधिपते नमः। मन्त्रपुष्प यजमानस्य भारे तिलकम्।